అందరికీ నమస్కారం. భక్తి సంగీతానికి స్వాగతం. నా పేరు శారదా కామేశ్వరి. ఓం మహాగణాధిపతయే నమః. ఓం శ్రీమాత్రే నమః. ఓం శివాయ గురవే నమః. శ్రీరాజరాజేశ్వరి స్థవః. या त्रैलोक्यकुटुम्बिका वरसुधाधाराभ्युसंतर्पिणी भूम्यादीन्द्रियचित्तचेतनपरा संविन्मयी सरस्वती ब्रह्मेन्द्राच्युतवन्दिते स महिषी विज्ञानदात्री सतां तां वन्दे हृदयत्रिकोणनिलयां श्रीराजराजेश्वरीम्। यां विद्येति वदन्ति शुद्धमतयो वाचां परां देवतां षट्चक्रान्तनिवासिनीं कुलपदप्रोत्साहसंवर्धिनीं श्रीचक्राङ्कितरूपिणीं सुरमणेर्वामाङ्कसंशोभिनीं तां वन्दे हृदयत्रिकोणनिलयां श्रीराजराजेश्वरीम्। या सर्वेश्वरनायिकेति ललितेत्यानन्दसीमेश्वरीति अम्बेति त्रिपुरेश्वरीति वचसां वाग्वादिनीत्यन्नदा इत्येवं प्रवदन्ति साधुमतयः स्वानन्दबोधोज्ज्वलाः तां वन्दे हृदयत्रिकोणनिलयां श्रीराजराजेश्वरीम्। या प्रातः शिखिमण्डले मुनिजनैर्गौरी समाराध्यते या मध्ये दिवसस्य भानुरुचिरा चण्डां सुमध्ये परं या सायं शशिरूपिणी हिमरुचेर्मध्ये त्रिसन्ध्यात्मिका तां वन्दे हृदयत्रिकोणनिलयां श्रीराजराजेश्वरीम्। या मूलोत्थितनादसन्ततिलवैः संस्तूयते योगिभिः या पूर्णेन्दुकलामृतैः कुलपथे संसिञ्च्यते सन्ततं या बन्धत्रयकुम्भितोन्मनपदे सिद्ध्यष्टकैर्नेढ्यते तां वन्दे हृदयत्रिकोणनिलयां श्रीराजराजेश्वरीम्। या मूकस्य कवित्ववर्षणसुधाकादम्बिनी श्रीकरी या लक्ष्मीतनयस्य जीवनकरी संजीविनी विद्यया या द्रोणीपुरनायिका द्विजशिशोः स्तन्यप्रदात्री मुदा तां वन्दे हृदयत्रिकोणनिलयां श्रीराजराजेश्वरीम्। या विश्वप्रभवाधिकार्यजननी ब्रह्मादिमूर्त्यात्मना या चन्द्रार्कशिखिप्रभासनकरी स्वात्मप्रभासत्तया या सत्त्वादिगुणत्रयेषु समता संवित्प्रदात्री सतां तां वन्दे हृदयत्रिकोणनिलयां श्रीराजराजेश्वरीम्। या चित्यन्तशिवादितत्त्वविलसत् स्फूर्तिस्वरूपा परं या ब्रह्माण्डकटाहभारनिवहन्मण्डूकविश्वम्भरी या विश्वं निखिलं चराचरमयं व्याप्य स्थिता सन्ततं तां वन्दे हृदयत्रिकोणनिलयां श्रीराजराजेश्वरीम्। या वर्गाष्टकवर्णपञ्जरसुखी विद्याक्षरालापिनी नित्यानन्दपयोनुमोदनकरी श्यामा मनोहारिणी सत्यानन्दचिदीश्वरप्रणयिनी स्वर्गापवर्गप्रदा तां वन्दे हृदयत्रिकोणनिलयां श्रीराजराजेश्वरीम्। या श्रुत्यन्तसुसुक्तिसम्पुटमहामुक्ताफलं सात्विकं सच्चित्सौख्यपयोदवृष्टिफलितं सर्वात्मना सुन्दरं निर्मूल्यं निखिलार्धदं निरुपमाकारं भवाह्लाददं तां वन्दे हृदयत्रिकोणनिलयां
श्रीराजराजेश्वरीं। या नित्याव्रतमण्डलस्तुतपदा नित्यार्चना वा तत्परा नित्या नित्यविमर्शिनी कुलगुरोर्वायप्रकाशात्मिका कृत्याकृत्यमतिप्रभेदशमनी कार्तांस्यात्मलाभप्रदा तां वन्दे हृदयत्रिकोणनिलयां श्रीराजराजेश्वरीं। यामुद्दिश्य यजन्ति शुद्धमतयो नित्यं पराग्नौ सृचा मत्या प्राणघृते प्लुतेन्द्रियचरुद्रव्यै समन्त्राक्षरैः यत्पादाम्बुजभक्तिदार्ढ्यसुरसप्राप्तै बुधाः सन्ततं तां वन्दे हृदयत्रिकोणनिलयां श्रीराजराजेश्वरीं। या संविन्मकरन्दपुष्पलतिका स्वानन्ददेशोत्थिता सत्सन्तानसुवेष्टनातिरुचिरा श्रेयःफलं तन्वती निर्धूताखिलवृत्तिभक्तधिषणा भृङ्गाङ्गना सेविता तां वन्दे हृदयत्रिकोणनिलयां श्रीराजराजेश्वरीं। यामाराध्य मुनिर्भवाब्धिमतरत् क्लेशोर्मिजालावृतं यां ध्यात्वा न निवर्तते शिवपदानन्दाब्धिमग्नः परं यां स्मृत्वा स्वपदैकबोधमयते स्थूलेऽपि देहे जनः तां वन्दे हृदयत्रिकोणनिलयां श्रीराजराजेश्वरीं। या पाशाङ्कुशचापसायककर चन्द्रार्धचूडालसत् काञ्चीदामविभूषिता स्मितमुखे मन्दारमालाधरा नीलेन्दीवरलोचना शुभकरी त्यागाधिराजेश्वरी तां वन्दे हृदयत्रिकोणनिलयां श्रीराजराजेश्वरीं। या भक्तेषु ददाति सन्ततसुखं वाणीं च लक्ष्मीं तथा सौन्दर्यं निगमागमार्धकवितां सत्पुत्रसम्पत्सुखं सत्सङ्गं सुखलत्रतां सुविनयं सायुज्यमुक्तिं परां तां वन्दे हृदयत्रिकोणनिलयां श्रीराजराजेश्वरीम्। इति त्यागराजविरचितं श्रीराजराजेश्वरी स्तवः। शुभम्।